देव्युवाच अहं विभूत्या बहुभिरिह रूपैर्यदा स्थिता तत्संहृतं मयैकैव तिष्ठाम्याजौ स्थिरो भव। ऋषिरुवाच ततः प्रवृत्ते युद्धं देव्याः शुम्भस्य चोभयोः पश्यतां सर्वदेवानामसुराणां च दारुणम् सर्वर्षैः सितैः शस्त्रैस्तथास्त्रैश्चैव दारुणैः तयोर्युद्धमभूद्युध्यः सर्वलोकभयङ्करम्। दिव्यान्यस्त्राणि शतशो मुचेयान्यथाम्बिका भवञ्च तानि दैत्येन्द्रस्तत्प्रतिघातकर्तृभिः मुक्तानि तेन चास्त्राणि दिव्यानि परमेश्वरे भवञ्च लीलयैवोग्रहुङ्कारच्चारणादिभिः ततः सरस्वतैर्देवी माक्षादयत सोऽसुरः सापि कुपिता देवी धनुश्चिक्षेदचेषुभिः छिन्ने धनुषु दैत्येन्द्रस्तथा शक्तिममाददे चिक्षेद देवी चक्रेण तामपश्य करे स्थितां ततः खड्गमुपादाय शतचन्द्रं च भानुमत अभ्यधावत्तदा देवीं दैत्यानामधिपेश्वरः तस्यापतत एवासु खड्गं चिक्षेद चण्डिका धनुर्मुक्तैः सितैर्बाणैश्चर्मचार्ककरामलम्